हरि ओम सुप्रभातम्। अहम् डॉक्टर रविंद्र शतपथी भुवनेश्वरात्। यस्य नास्ति स्वयं प्रज्ञा शास्त्रम् तस्य करोति किम् इति अस्य उपरि वक्तुकाम अस्मि। शास्त्रेषु विद्यते विशालकुलसम्भवाः मानवाः यद्यपि रूपयौवनसम्पन्नाः विद्या हीनेनः कदापि कुत्रापि शोभायमानाः न सञ्जायन्ति। तथा हि उक्तं रूपयौवनसम्पन्नः विशालकुलसम्भवाः विद्याहीनाः न शोभन्ति निर्गन्धा इव किंसुका। अतः सर्वेषामपि विद्याध्ययनं करणीयं। परन्तु यस्य स्वयं प्रज्ञा नास्ति विचारबुद्धि नास्ति सः विद्याहीनः भवति। स्व नाम अधिकारी च भूत्वा अनामधेयः भवति। संसारे तस्य आविर्भावः तिरधानं तु विस्मृतिं व्रजतः। पण्डितानां मध्ये सः प्रज्ञाहीनः अनामधेयः हंसमध्ये बको यथा हास्यास्पदं भवति। सुनामविमण्डितस्य प्रज्ञावतस्य नाम इतिहासपृष्ठायां स्वर्णाक्षरेण लिपिबद्धं भवति। प्रज्ञाबलेन पुस्तकस्थाः विद्याः तस्य अधीनाः भवन्ति। परन्तु यस्य प्रज्ञा नास्ति सः यदि पुस्तकं बहुवारं पठति तथापि शास्त्रार्थम् अवगन्तुं न पारयति। प्रश्ने पृष्टे अपि स उत्तरं दातुम् असमर्थः भवति। एतदर्थम् उक्तमस्ति पुस्तकस्ता या स विद्या परहस्तगतं धनं कार्यकाले समुत्पन्ने न स विद्या न तत्तनं। प्रज्ञहीनं जनं प्रति शास्त्रं निष्क्रियं भवति। अतः शास्त्रं सम्पूर्णतः निष्फलं मर्कटहस्तगतमणि इव प्रज्ञाहीनं निकषशास्त्रं मूल्यहीनं भवति। प्रज्ञाहीनाय यदि केनापि सुशास्त्रं प्रदीयते तत्शास्त्रं प्रज्ञाहीनस्य कृते निष्फलं भवति। शास्त्रस्य माधुर्यं न ज्ञात्वा सः मङ्गलवान् भवति, तस्य अपमानं सर्वे कुर्वन्ति। अतः संसारस्य भारतुल्य अयं प्रज्ञाहीन नरः अपमानं सदा सर्वदा लभत एव। यथा अन्धस्य कृते दर्पण निष्फलः तथा प्रज्ञाहीनस्य कृते शास्त्रं निष्फलं भवति। अतः साधु उक्तं यस्य नास्ति स्वयं प्रज्ञा शास्त्रं तस्य करोति किं लोचनाभ्यां विहीनस्य दर्पणः किं करिष्यते। प्रज्ञाहीनाय शास्त्रकथा न रोचते। यथा शुकराय पक्वरम्भाफलं न रोचते तथा गर्दभानां कृते मिष्ठान्नं निष्फलं। यथा मृगाणां वनस्थितैः रत्नैः प्रयोजनीयता नास्ति तथा मूर्खस्य कृते शास्त्रकथा निष्फलः भवति। तर्हि अत्रैव अस्माभिः ध्यातव्यं यस्य स्वकीयस्य बुद्धिः अस्ति सः सर्वत्र विजयं लभते। विजयः तस्य चरणस्पर्शं करोति। अतः ते गर्दभं मित्रत्वेन सर्वान् आलिङ्गनं कुर्वन्ति येषां सविधेः स्वप्रज्ञा अस्ति। प्रज्ञाहीननरः समाजे अस्मिन् उपहासं गच्छति। अतः स्वस्य प्रज्ञा सर्वत्र एव अस्माभिः
आनेतव्या अन्यथाः मानहानि शरीरपीडा धनहानि इत्यादिकं भविष्यति इति अहं मन्ये। सुप्रभातं सर्वेभ्यः, नमो नमः, हरि ओम्।